वेलकम टू आइडिलिक रूट्स। आप देख रहे हैं अपना फेवरेट चैनल आइडिलिक रूट्स। अगर आप इस चैनल के लिए नए हैं तो कृपया इस चैनल को सब्सक्राइब कर लें और साथ ही साथ बेल आइकन बटन प्रेस कर लें। इस एजुकेशनल चैनल को सपोर्ट करने के लिए इसे लाइक और दोस्तों व फैमिली ग्रुप में शेयर भी जरूर करें। अध्यापकों के लिए संस्कृत में भाषण नंबर 3, स्पीच ऑन इंडिपेंडेंस डे फॉर टीचर्स इन संस्कृत। आदरणीय मुख्यातिथि प्राचार्य उपप्रधानाध्यापकै प्रियाः छात्राः, अद्यतन स्वातंत्र्य दिवसस्य कार्यक्रमे भवद्भ्यः सर्वेभ्यः हार्दिकं शुभकामना तथा च सर्वेभ्यः हार्दिक अभिवादन। खलु अतीव सुखदा अवसर यत् अस्मिन् वर्षे वयं स्वातन्त्र्यस्य 77 वर्षाणि सम्पन्नवन्तः। अद्य अस्मिन् अवसरे भवता सर्वेषां सम्बोधनं कृत्वा अहं बहु प्रसन्ना अनुभवामि। एकः भारतीयः इति नाम्ना वयं अगस्तमासस्य 15 दिनाङ्के अतीव गौरवम् अनुभवामः। यतोहि अस्मिन् दिने अस्माकं पूर्वजः वर्षाणां संघर्षस्य त्यागस्य च अनन्तरम् अन्ततः अस्माकं मातृभूम्याः स्वातन्त्र्यं प्राप्तवती। पूर्वजैः कृतं त्यागं कदापि न विस्मर्तव्यम्। स्वतन्त्रतायाः च सदैव आदरः कर्तव्यः। अपि च अस्माकं हृदये देशभक्तिभावः स्थापनीयः। यतः यदि वयं एतत् न कुर्मः तर्हि अस्माकं पूर्वजानां क्रान्तिकारिणां च अपमानः भविष्यति। अस्माकं देशः सर्वदा समृद्धः आसीत्, अतः सः स्वर्णपक्षी इति अपि उच्यते स्म। आङ्ग्लाः अस्मान् प्रत्यक्षतया आक्रमणं न कृतवन्तः, अपितु व्यापारस्य नामधेन स्वस्य धूर्ततया वञ्चननीतिभिः च अस्माकं देशस्य विभिन्नान् भागान् आक्रान्तः, यस्य कृते ते विभाजनं शासनं च इत्यादीनां नीतीनां आश्रयं कृतवन्तः। वयं सर्वे जानीमः यत् अस्माकं देशः विविधतापूर्णः अस्ति, तथा च आङ्ग्लाः अस्य लाभं गृहीत्वा धर्मस्य, जातिस्य, वर्गस्य, सम्प्रदायस्य च आधारेण अस्मान् विभक्तवन्तः, तथा च वयं भारतीयाः तेषां एतद् धूर्तव्यवहारं न परिचिनुवन् परस्परं लोस्ट इत्यस्य विरुद्धं युद्धं कर्तुम् आरब्धाः। किमपि प्रियम् यदा आङ्ग्लानां एषः कष्टप्रदः दमनकारी व्यवहारः सर्वान् सीमा लङ्घितवान् तदा चन्द्रशेखर आजाद, भगत सिंह, सुभाष चन्द्र बोस, लाला लाजपत राय, रानी लक्ष्मीबाई इत्यादयः अनेके स्वातन्त्र्य सेनानी अग्रे आगत्य एतस्याः स्थितिः साहसेन सम्मुखीकृत्य आङ्ग्लान् चालने सफलाः अभवन्। तान् अस्माकं देशात् बहिः एतेन सह स आङ्ग्लानां कुटिलनीतिः अपि उजागृतवान्, येषां अन्तर्गतं ते अस्माकं देशे स्वशासनं स्थापयितुम् इच्छन्ति स्म। बहुसङ्घर्षाणाम् अनन्तरं जनानां सङ्गठितप्रयत्नेन च वयं स्वातन्त्र्यप्राप्त्यर्थं सफलाः अभवम्। अस्माकं क्रान्तिकारिणः तत् सुवर्णस्वप्नं दृष्टवन्तः, यस्मिन् अस्माकं देशः पूर्णतया स्वतन्त्रः भविष्यति, तथा च एतस्य स्वप्नस्य पूर्तये ते न केवलं युद्धं कृतवन्तः, अपितु मातृभूमिकृते स्वप्राणान् अपि बलिदानं कृतवन्तः। अस्मिन् सम्पूर्णे काले अस्माकं देशः अनेकानां कष्टानां सामना कृतवान्, तथापि एकदा स्वातन्त्र्यं प्राप्तवन्तः वयं कदापि पश्चात् न पश्यन्तः। अस्माकं देशः विज्ञान प्रौद्योगिक्याः, कृष्युद्योगे च तीव्रगत्या प्रगतिं कुर्वन् अस्ति। अस्मिन् काले अस्माकं देशे बहवः आतङ्कवादिनां आक्रमणाः, राजनैतिक घोटालाः च अभवन्, येन अस्माकं देशस्य अर्थव्यवस्था एकता च कम्पिता। परन्तु अद्यापि अस्माकं देशः तया एव उत्साहेन च अग्रे गच्छति। अतः वयं शपथं कुर्मः यत् वयं सर्वदा स्वकर्मणा स्वदेशस्य गौरवं वर्धयितुं प्रयत्नशीलाः भविष्यामः। अस्माकं पूर्वजानां महान् क्रान्तिकारिणा च बलिदानं कदापि व्यर्थं न गच्छामः इति। सर्वेभ्यः धन्यवादः। अतः वयं मिलित्वा वदामः मम भारत माता महान् अस्ति। भवद्भ्यः सर्वेभ्यः सुप्रभातम्। अनेन सह च अस्मिन् स्वातन्त्र्यदिने भवद्भ्यः सर्वेभ्यः शुभकामना। छात्राः,
भवान् सर्वे आश्चर्यचकिताः भविष्यन्ति यत् अद्य स्वातन्त्र्यदिने अस्माकं विद्यालये एषः कार्यक्रमः किमर्थम् आयोजितः। यदा तु प्रत्येकं समये एकदिनपूर्वम् एषः कार्यक्रमः आयोजितः भवति। अतः अहं भवद्भ्यः वदामि यत् एषः निर्णयः विद्यालयसमित्या एव कृतः यत् अयम् अवसरः अधिकः विशेषः भवितुम् अर्हति। अस्माकं देशे स्वातन्त्र्यदिवसः राष्ट्रियविश्रामः इति घोषितः अस्ति, तथा च यथा वयं सर्वे जानीमः अगस्तमासस्य 15 दिनाङ्के आचर्यते। अद्य ऐतिहासिकः दिवसः अस्ति यदा अस्माकं पूर्वजानां संघर्षैः बलिदानेन च अस्माकं देशस्य स्वातन्त्र्यं प्राप्तम्। अतः अस्माकं भारतीयानां कृते अयं महत्त्वपूर्णः दिवसः अस्ति। महात्मा गान्धी, भगत सिंह, सुभाष चन्द्र बोस इत्यादयः क्रान्तिकारिणः अस्माकं देशं दास्तायाः बेड्योः मुक्तीकर्तुं स्वप्राणान् बलिदानं कृतवन्तः। अतः तान् सर्वान् महात्मानान् स्मरामः ये स्वस्य कृते न जीवन्ति स्म अपितु स्वमातृभूमेः कृते जीवन्ति स्म। एतदतिरिक्तम् अस्माकं देशस्य प्रति भक्त्या कार्यं कृत्वा अस्माकं राष्ट्रस्य एकतायाः अखण्डतायाः च हानिकारकं किमपि न कृत्वा वयं स्वक्रान्तिकारिणां स्वातन्त्र्यसेनानिना च यथार्थतया श्रद्धाञ्जलिम् अपि दातुं शक्नुमः। अस्मिन् देशे जन्म प्राप्य अस्य देशस्य नागरिकत्वेन अस्माकं देशस्य गौरवम् आनेतुं अस्माकं कर्तव्यम् अस्ति। अस्मात् न अपेक्षितं यत् वयम् उत्साहेन युद्धं कुर्मः, अपितु अस्माकं देशस्य हिताय यथाशक्ति कार्यं कर्तव्यम्। यतः एषः सत्यार्थे देशभक्तिः एव। व्यक्तिः व्यवसायेन वैद्यः, अभियन्ता, शिक्षकः वा पायलटः वा इति महत्त्वं नास्ति। महत्वपूर्ण वस्तु अस्ति यत् वयं यत् किमपि कार्यं कुर्मः तत् वयं पूर्णपरिश्रमेण प्रामाणिकतया च कुर्मः। एतदतिरिक्तं वयं कस्यचित् हानि न कृत्वा परिश्रमेण स्वमातृभूमिसेवा कर्तव्या, येन अस्मासु भ्रातृत्व, दया, सत्यता इत्यादयः गुणाः विकसिताः भवन्ति। वञ्चकः दुष्टः न केवलं स्वपरिवारस्य नाम अपितु सम्पूर्णराष्ट्रस्य नाम अपि कलङ्कयिष्यति। तथा च अस्माकं राष्ट्रस्य तादृशानां जनानां आवश्यकता नास्ति। अस्माकं देशे एतादृशानां जनानां आवश्यकता वर्तते ये कर्मठाः ईमानदाराः च सन्ति। अतः छात्राः, यतः भवन्तः सर्वे अस्य देशस्य भविष्यं भवन्ति, तथैव भवद्भ्यः अपेक्षितं यत् भवन्तः एतादृशे मार्गे गमिष्यन्ति, अस्माकं देशस्य कदापि निराशां न करिष्यन्ति इति आचरणं च अनुसरिष्यन्ति। अस्माकं देशः अतीव समृद्धः भूमिः अस्ति, यत्र विभिन्न प्रकारस्य सांस्कृतिक, धार्मिक, सामाजिक, नैतिक मूल्यानां अनुसरणं कुर्वन्तः जनाः निवसन्ति। आयुर्वेदस्य, विज्ञानस्य च क्षेत्रे वयं प्राचीनकालात् एव शीर्षस्थाने स्मः। एतेषां गुणानां कारणात् अन्यदेशानां तुलने भारतदेशः अत्यन्तं लोकप्रियः अस्ति। अस्माकं भारतं विशाल सांस्कृतिक, सामाजिक, भौगोलिक विविधतायाः कृते अपि प्रसिद्धम् अस्ति। अतः अस्माभिः गर्वः भवितव्यः यत् भारत सदृशे देशे यः विश्वस्य बृहत्तमः लोकतन्त्रः, द्रुतगत्या विकासशीलः देशः च अस्ति। दूरसञ्चारः, हरित क्रान्तिः, अंतरिक्ष प्रौद्योगिकी इत्यादिषु क्षेत्रेषु वयं सफलता प्राप्तवन्तः। एतेन सह अधुना सूचना प्रौद्योगिक्याः क्षेत्रे उद्यमान देशेषु अन्यतमः स्मः। आशासे यत् आगामिषु काले अस्माकं देशः प्रत्येकस्मिन् क्षेत्रे प्रगतिं करिष्यति, विश्वस्य अग्रिम महाशक्तिरूपेण स्वं स्थापयति। मम पक्षतः अहं केवलं भवद्भ्यः सर्वेभ्यः एतत् वक्तुम् इच्छामि स्म। जय हिंद, जय भारत, धन्यवाद। दोस्तों, यदि आपको ये भाषण पसंद आया हो तो इस चैनल को लाइक, सब्सक्राइब और शेयर जरूर करें। यदि हो सके तो अपने फ्रेंड्स व फैमिली ग्रुप्स में भी शेयर करें। थैंक्स फॉर वॉचिंग दिस चैनल। जय हिंद, जय भारत।